श्रीआञ्जनेयसहस्रनामस्तोत्रम् ध्यानम् प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम् गोष्पदीकृतवारासिं पुच्छमस्तकमीश्वरम् ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितम् वामहस्तसमाकृष्टदशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। स्तोत्रम् हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महल्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः गोष्पदीकृतवारेशः पूर्णकामो धरापतिः रक्षोज्ञः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहत्ता शक्तिनेता शक्तिराक्षसमारकः अक्षज्ञो रामदूतश्च शाकिनी जीविताहरः बभूकारः तारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्श्रितो हरिश्रेशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वालिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारी कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताथमारज्ञो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः
पुण्यश्रवणकीर्तनः पुण्यकीर्ति पुण्यगीति जगत्पावनपावनः देवे सोमितरोमाथ रामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्यरातिद्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणः प्राणदाता च सीताजीवनहेतुकः रामध्यायी हृषीकेशो विष्णुभक्तो जटीबली देवारिदर्पहा होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपःसाध्यो महेश्वरः जानकी घनशोकोत्थतापहर्ता पराशरः वाङ्मयः सदसद्रूपः कारणं प्रकृतिः परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्धो यातु धानरिपुप्रियः छायापहारी भूतेशो लोकेशः सद्गतिप्रदः लवङ्गमेश्वरः क्रोधसंरक्तलोचनः क्रोधहत्ता तापहत्ता भक्ता भयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुद्भास्मान् यमो निर्वृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः केतुर्मरुत्ताता धाता हत्ता समीरजः मशकीकृतदेवारिदैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविकव्यं हव्यवाहः प्रकाशकः स्वप्रकाशो महावीरो मधुरोमितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिजगदन्तो ह्यनन्तरः विपाप्मा निष्कलं कोऽथ महान् महदहङ्कृतिः खं वायुः पृथिवी चापो वह्निर्दिक्कालये कलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भोचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्यबुद्धिधो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सत्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः कल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मस्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मत्ता श्रुतिर्गाथा स्मृतिर्मणुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्मा ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहत्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहत्यशाः
बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहत्कलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्ते बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितः श्रेशो दिव्यौषधिवशः खगः शाखामृगः कपीन्द्रोऽथ पुराणप्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्ददयीशिता गोपालो गोपतिर्योद्धा कलिस्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिश्चितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखी सुखं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिंकारमानगः नेति नेतेति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठश्च्यवनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमोथा सहस्रास्य सहस्राक्ष सहस्रपात् कामजित् कामदहनः कामः काम्यफलप्रदः मुद्रोपहारी रक्षोज्ञः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महद्धिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनः सिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः
सप्तच्छन्दोनिधिः सप्तच्छन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गी भ्राजिष्णुजिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहसातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्युस्तुतस्तुत्यस्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्च भीष्टदो निष्टनाशनः अत्थो नत्थापहारी च समर्थो रामसेवकः अत्थे धन्यो सुरारातिः पुण्डरीकाक्षात्मभोः संकर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुः रुद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेताघनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःखसातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः अस्तूलस्त्वरणुर्भर्गो देवसंसृतिनाशनः अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्ड
कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्दविग्रहो नल्पनाशनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखसिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णः कपालभृत् अनुकूलोक्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्रक्षः प्रभुदृढः अष्टाङ्गयोगफलभुः सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनोध्वजः योगिनी वृन्दवन्द्यः श्रीशत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुधृतदण्डोदशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धः प्रमोदानन्दः सप्तजिह्वपतिद्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयः हृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समिद्वह्निः षड्ऋतुः सर्व ईश्वरः फलभुक् फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोत्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसति धीमः सर्वदुष्टनिबर्हणः पूज्यस्वामी जलस्वामी शूलीमाली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतप्रभञ्जनः सद्यो जातः कामगतिज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुग्रश्च कामधुक् सदा गतिर्मातरिस्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवान् स्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीरामपादसेवाधुरन्धरः इदं नाम सहस्रं तु योधीते प्रत्यहं नरः
दुःखौघो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरम् वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम् त्रिकालपठनादस्य सिद्धिः स्यात्करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकांसोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिविद्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयेद्वा समाहितः सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः इति श्रीहनुमत्सहस्रनामस्तोत्रम्।